ऊरु तदशज वैश्यः पद्म्याङ्गुशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रान्द्वायुष प्राणसमुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशैष्णोद्योः समवर्तन् कल्पयन्न जत्पुरुषेण विखादेवाजग्निमतन्वता वसन्तौ स्यासीदाज्यं ग्रीग्मैदमः शरद्दविः सप्तास्यासन् परिदयस्त्रीः सप्तसमिधा कृताः देवाय जग्न्यन्तन्वाना अबधनन् पुरुषं पशुं जग्नेन जग्नमय स्यासीत् किं बाहु किमुरु पादाव चेते ब्राह्मणौ सिमुखमासीत् बाहु राजन्यः कृतिवादिनिमतन्वता वसन्तो स्यासीदाज्यं ग्रीग्मैदमः शरद्दविः सप्तास्यासन् परिदयस्त्रीः सप्तसमिधा कृताः देवाय जग्न्यन्तन्वाना अबधनन् पुरुषं नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्भावे सह चरण